चतुर्थ स्कंदः अथ सप्तमोऽध्यायः फ्रॉम श्लोका 45 रामणा ऊचुः त्वं क्रतुस्त्वं हविस्त्वं हुताशस्वयम् त्वं हि मन्त्रः समिद्धर्भपात्राणि च त्वं सदस्पृथ्विजो दम्पती देवता अग्निहोत्रं स्वदा सोम आज्यं पशुः त्वं पुरादां रसाय महासूकरो संश्रया पद्मिनीं वारणेन्द्रो यथा ूयमानो नगल्लीलया योगिभिः युज्जहर्तत्रयी गात्र यज्ञक्रतुः सप्रसीद त्वमस्माकमाकाङ्क्षताम् दर्शनं ते परिभ्रष्टसत्कर्मणाम् इत्यपाने नृपल्नाम्नि यज्ञेशते यज्ञविघ्नाक्षयं यान्ति तस्मै नमः मैत्रेय उवाच इति दक्ष कविर्यज्ञम् भद्ररुद्रावमर्षितम् कीर्त्यमाने हृषीकेशे सन्निन्ये यज्ञभावने
भगवान् स्वेन भागेन सर्वात्मा सर्वभागभुक् दक्षं बभाष आभाष्य प्रीयमान इवानघ श्रीभगवानुवाच अहं ब्रह्मा च सर्वस्य जगदः कारणं परम् आत्मेश्वर उपद्रष्टा स्वयं दृग् अविशेषणः आत्ममायां समाविश्य सोऽहं गुणमयीं द्विज सृजन् रक्षन् हरन् विश्वम् दध्रे संज्ञां क्रियोचिताम् तस्मिन् ब्रह्मण्यद्वितीये केवले परमात्मनि ब्रह्मरुद्रौ च भूतानि भेदेन आज्ञोऽनुपश्यति यथा पुमानस्वाङ्गेषु पाण्यादिषु क्वचित् पारक्य बुद्धिं कुरुते एवं भूतेषु मत्परः त्रयाणाम् एकभावानाम् यो न पश्यति वैभिदाम् सर्वभूत
सर्वभूतानां ब्रह्मण् शान्तिम् अधिगच्छति। मैत्रेय उवाच एवं भगवतादिष्टः प्रजापतिपतिर्हरिम् अर्चित्वा क्रतुना स्वेन देवान् उभयतो यजत्। रुद्रं च स्वेन भागेन उपादावत् समाहितः कर्मणा उदवसानेन सोमपानितरानपि उदवस्य सहर्दिग्भिः प्रश्नौ अवभृतं ततः तस्माऽप्यनुभावेन स्वेनैव वाप्तराधसे धर्म एव मतिं दत्त्वा शास्त्रे दिवं ययुः। एवं दाक्षायणी हित्वा सती पूर्वकलेवरम् जज्ञे हिमवत क्षेत्रे सेनायाम् इति शुश्रुम। तमेव दयितं भूय आवृङ्क्ते पतिम् अम्बिका अनन्यभावैकगतिम् शक्तिस्तुप्तेव पूरुषम्
श्रीमद्भगवतः शम्भोः कर्मदक्षाद्वरद्रुहः भगवताच्छिष्यात् सुतं भागवताच्छिष्यात् उद्धवान् मे बृहस्पतेः इदं पवित्रं परमीश चेष्टितम् यशस्यम् आयुष्यम् अघौगमर्शनम् यो नित्यदा कर्ण्यनरोऽनुकीर्तयेत् दुनोत्यघं कौरव भक्तिभावतः पाडुत्तु